नमुता चेतो धृतिश्च ज्योतिरन्तरामृतं प्रजासु यस्मान्दायिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जैनेदं भूवनं भविष्यत्परिगृहीतमवृतेन सर्वं तेन दृष्टायते सप्ताहोदा तन्मे मनः शिवसङ्कल्पमस्तु जिस्मिन् च सामजो भुङ्के जिस्मिन् प्रतिष्ठिता रथनाभाविवाराः जिस्मिंश्चितगो सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिर्ष्व इव जन्मनुप्यान्नेमीयते तेषु गर्भाजिन इव प्रतिष्ठं यदजिरं यविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरि ओम् सहस्रशीर्षा पुरुषा सहस्राक्ष सहस्रपात सभो निग्धुं सर्वाद्भृतवाद्यतिष्ठब्दसाङ्गुलं पुरुष एवेदगुं सर्पञ्चभूतं शिक्षावाभ्यं माहुतामृततुषि सानो जधन्येनातिरोहति एतावानस्य महिमा दोज्यायांश्च पुरुषः द्वादश विश्वाभूतानि त्रिपादस्य देतं दिवि त्रिपादोर्ध्व उदयत् पुरुषः पादोष्येह भवत् पुनः ततो विकरावत्सा सनानसनि अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तद्वात्र्यात् सर्वभूताः सम्भृतं परिखराज्यम् असोश्चौशिखरे वायव्य चारण्या ग्राम्यश्च तस्मात् यज्ञात् सर्वभूतरिचः सामान्ये चितनीरे छन्दागुंसे चितनीरे तस्माद्याजस्तस्मादजायत तस्मादजायन्तजेके शोभयादतः कामो अजनिरे तस्माज्जाता अजामया चन्द्रमरे पुरोक्षन्मुरुगं जातमग्रतः तेन देव अयजन्त सद्य ऐकयस्य यत्पुरुषं व्यददुः कदिदभ्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमोरोपादा उचेत् ब्राह्मणोऽस्य मुखमासीत् बाहु राजन्याः कृतः ऊरु तस्य द्वैष्यः पृथिव्याघ्नोद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुः प्राणस्य मुख अग्निरजायत नाभ्यासेदन्तरिक्षगुंसेर्षोर्द्यौः समवर्तत पृथिव्याम्भूमृतिसः श्रोत्रा तथा लोकागर्भयन् चित्पुरुषेण हविक देवाचित्रमतन्वत वशं तस्य सेदाज्यङ्ग्रीक्मैध्वा शरद्दविः सप्तास्यासन् परिदस्त्रीः सप्तसमिधा कृताः देवाजितिगृहन्तन्नवान् अवसरन्नपुरुखं वसुं चित्रेण चित्रमयजं तदेवास्तानि धर्माणि प्रथमन्ये सन्नते अनागं महिमानः सचन्तजरपूर्वे जात्याः सन्ति देवाभ्यः संभृतः पृथिव्यैरसच विश्वकर्मणः समवर्तताग्रेति सिद्धिवष्टाद्विदधरूपभिः तन्नमर्तस्य देवत्वमाजा नमगरे वेदां तं पुरुखं महन्तमाद्यवर्णं तमसा परस्तात् तमेव विदित्वाति मृत्युमेतेनान्यः पन्थाद्विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरज यमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् तस्त्रभुवनानि विश्व जो देवेभ्यः तपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देव अग्रे तद्ब्रुवन् तवेवं ब्राह्मणो प्रियास्य देवा असन्वसे श्रेष्ठ देर्षेश्च बहु रात्रे पार्श्वे नक्षत्राणि रूपमस्मिनो व्यातम् ईशान्यकाळा मुम् एकाळ सर्वलोकम् एकाळ